नमो नमः सर्वेभ्यो सादरं वन्दे अद्यतन चलच्चित्रस्य विषयः गूगल साइट्स मध्ये एकं अन्तर्जालक्षेत्रं सृजित्वा तस्य संपादनं कथं करणीयम् इति किञ्च दानीं नरसिंहाचार्यवर्यो नाम एकः निवृत्त प्राध्यापकः बहु सम्यक् रीत्या शिशुपालवधपाठं करोति सः पाठयन् अस्ति मम प्रस्तावः आसीत् अन्तर्जाले अपि किमपि सः लिखतु इति सः तेन नितरां सन्तुष्टः आसीत् परन्तु सम्पादनं कथं करणीयम् इति जिज्ञासति सः अतः विशेष्य तस्य कृते एतत् चलच्चित्रं सृज्यते पश्यामः इदानीं चिन्तयन्तु अस्य पृष्ठस्य अहं सम्पादनं कर्तुम् इच्छामि अत्र किमपि योजितुम् इच्छामि कथं करणीयं नाम अत्र उपरि एतत् अङ्कनी सदृशमस्ति खलु तत्र नुदितव्यं तत्र नुदामि प्रथमम् एवं नोदनं कृत्वा अनन्तरं यत्किमपि लिखितुं शक्नोमि उदाहरणाय एतत् उदाहरणाय इति कृत्वा अहं किमपि पेस्ट् कर्तुं शक्नोमि पेस्ट् कथं करणीयम् एवं पेस्ट् इति क्षम्यताम् एतत् किमपि अन्यत् आगतम् एवं पेस्ट् कर्तुं शक्नुमः वयम् उदाहरणाय अहं तेन गुरुणा एव प्रेषितं किमपि स्वीकृत्य तत्र स्थापयितुं प्रयत्नं करोमि अत्र कापि करोमि कापि इति कृत्वा अत्र आगत्य अत्र एवं रैट् क्लिक् कृत्वा पेस्ट् करोमि एवं कृतं खलु आम् एवं त्रित्रिंशत्तमश्लोकस्य विवरणम् अत्र लिम्पितमस्ति अस्य अक्षराणाम् अत्र अक्षराणां मात्रा अधिका करणीया चेत् एवं करणीयम् एवं 10 पायिण्ट् इति अस्ति खलु तत्र गत्वा 12 पायिण्ट् इति करोतु अथवा 16 पायिण्ट् इत्येव करोतु भवतु अक्षराणि बृहन्ति अभवन् खलु एवं सम्पादनं कृतवन्तः परन्तु अत्रैव न समाप्तम् अन्ते गत्वा एतत् सेव् इति अस्ति खलु तस्य नोदनं करणीयं तस्य नोदनं कृत्वा वयं अस्य रक्षणं साधितवन्तः इदानीम् अन्यः कश्चित् एवं गत्वा नूतन अन्तर्जालपृष्ठे शिशुपालवध इति स्थापयति चेत् सः अस्माभिः योजितम् एतद् नूतनम् अंशं द्रष्टुं शक्नोति अन्तर्जालक्षेत्रे पुनः किमपि सम्पादितव्यं चेत् तत्र अङ्कनी अस्ति खलु तद् नुदित्वा किमपि योजयितुं शक्नुमः वयम् एवं गूगल् सैट्स् इत्यत्र अन्तर्जालक्षेत्रस्य सम्पादनं क्रियते इति भवतु धन्यवादः